नाभिञ्जाम्बवदाश्रयः पातु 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 नाभिञ्जाम्बवदाश्रयः पातु
नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु नाभिञ्जाम्बवदाश्रयः पातु। नमस्कार। प्रस्तुतकर्ता वैद्य ऋषिकेश बाळकृष्ण मेहत्रे। मोबाइल नंबर 9422016871। आमची वेबसाइट www.mehtre.ayurveda.com। आमचं यूट्यूब चॅनल www.youtube.com/mehtre ayurved/। नमस्कार।